सिर्फ अल्ट्राटेक ही। अल्ट्राटेक ही क्यों? आप ही ने तो कहा था कि घर जिंदगी में सिर्फ एक ही बार बनता है। घर एक, मौका एक, इसलिए सीमेंट भी देश का नंबर एक। अल्ट्राटेक, इंडिया नंबर वन सीमेंट। शुद्ध भाषा पुरातन कालात भारतीय ही तत्व चिंतक ही नित्यम आसेविता। ऐ भो हो, संस्कृतामृतम एतत् पातुम नित्यम प्रयतन्ते वैदेशिकाः अपि। सत्यम अभिहितं त्वया, यथा हि फ्रांस देशीयाः लोकाः भारतस्य संस्कृतिं भाषां च प्रति गहनाभिरुचिं संदधते। प्रिय दर्शकाः, फ्रांस देशीयम् एतत् संस्कृत प्रेम अधिकृत्य वृत्तमेकं प्रस्तुमः अत्र वार्तावल्याम्। फ्रांस देशः विश्वस्मिन्नपि विश्वे सर्वजनानां कृते अस्ति आकर्षणभूतः सर्वथा राष्ट्रविशेषः। तत्र हि भारतात् सुदूरे फ्रांस देशे दृश्यते भारतीय संस्कृति समाराधन विवर्धन परौ दंपती संस्कृत शास्त्र संरक्षण निमग्नौ विशेषौ। I am born in a Sanskrit library. Here are a number of books which were my father's library, and I have added some more, many more. So I have always heard my father speaking about Sanskrit and countries of the Far East. My father-in-law Jean Filioza, he was not only a Sanskrit scholar, also a Tamil scholar. He was a very great Indologist. And renowned Indologist all over the world. स्वपितुः अर्थात् डॉक्टर जॉन फिलियोजा इत्येतस्मात् संस्कृत दीक्षां प्राप्य एव फ्रांस देशीयेन वैयाकरणेन डॉक्टर पियर सिल्वन फिलियोजा वर्येण साम्प्रतं यावत् संस्कृत व्याकरण शास्त्रस्य फ्रेंच भाषायाम् अनेकान् ग्रंथान् प्रकाश्य संस्कृत भाषायाः कृतः अस्ति महान् प्रसारः। The Patanjali's Mahabhashya, a great work in Vyakarana, the greatest work in Vyakarana of around the Christian beginning or just two centuries before Christ. This is a very difficult text, but a very beautiful one, and I was very enthusiastic to learn to study this book. I have translated some parts in French, and I have always been insisting that the real, the beautiful Sanskrit is a Sanskrit which is understood with a good knowledge of Panini's Ashtadhyayi. Here, French people are very much interested to know about Indian culture through Sanskrit texts, or other Indian languages also. But Sanskrit is more interesting for them because they have heard so much about Sanskrit. So, and especially those who study yoga and Ayurveda, these people are much interested in knowing Sanskrit because they know when they study yoga, they refer to this Bhagavad Gita. डॉक्टर पियर सिल्वन फिलियोजा वर्यः तस्य भार्या च वसुंधरा अनुदिनं फ्रांस देशीयान् संस्कृतं प्रति उत्साहयितुं स्तः कटिबद्धौ। निश्चयेन समेषां कृते एतौ भारत भारती सुगंध प्रसारकौ प्रेरणास्रोतौ भूतौ। वार्तावल्यै सुनीलः जोशी। ज्ञानोपासनायाः एषा एव सनातनी परंपरा कालानुरूप परिष्कार पुरस्सरम् अव्याहतम् अनुपाल्यते संस्कृतामृत पिपासुभिः। सत्यम् एवं विधा एव संस्कृतामृत पिपासुः प्रथित यशाः देशे विदेशेषु च भारतीय संस्कृति संस्कृत संरक्षकः शास्त्र दक्षः ही विद्वान् वार्तावली सौभाग्यवशात् उपस्थितः अस्ति अद्य त्रिज्या तिथि रूपेण। तेन सह एव साधितं त्रिज्या प्रभागान्तर्गतं संस्कृतमयं संवाद विशेषं पश्यामः तावत्।
संस्कृत जगति स्वनामधन्यं शास्त्रानुभविनं सांप्रतं दिल्ली विश्वविद्यालये नवनियुक्तं संस्कृत विभागाध्यक्षं आचार्यं प्रोफेसर ओमनाथ विमलीवर्यं अहम् अभिवादये। प्रणामाः महोदय। वार्तावल्यः साक्षात्कार सरण्याम् अहम् भवतः स्वागतं करोमि। अनेन आमन्त्रणेन आत्मानं बहु संस्कृतं विभावयामि। साधुवादानां शतं शतं, अभिवादानां शतं शतं। प्रथमं तावत् प्रष्टुमिहे यत् भवतां संस्कृतशिक्षणारम्भः कथं जातः, भवद्भिः कुत्र संस्कृतशास्त्राणि अधिगतानि? मम मातृपितृपादानां वैदिकधर्मं प्रति, सनातनसंस्कृतिं प्रति निष्ठा वा भवतु, तेषां प्राचीनभारतीय आर्षबोधं प्रति अभिरुचिर्वा भवतु, निष्ठा वा भवतु, मामकमेव किमपि सौभाग्यजातं वा भवतु, यस्मात् कस्मादपि कारणात् द्वादशवर्षदेशीयो अहं, संस्कृतशास्त्राणि वैशिष्ट्येन अध्येतुं तैः तदानीन्तने मूर्धन्ये बहुविश्रुतकीर्तिनि विद्यासंस्थानके आर्षगुरुकुलयज्ञतीर्थ एटाख्ये अहं सम्प्रेषितः। तत्र पण्डितप्रवराणाम्, आचार्यविश्वदेवप्रभृतीनां गुरूणां पादपद्मयोः उपविश्य सामान्यतः संस्कृतवाचो अभ्यासस्य, विशेषतश्च त्रिमुनिव्याकरणशास्त्रश्रवणस्य महदेव किञ्चित् सौभाग्यजातं मया तत्र आसादितम्। तदनु अत्र दिल्लीविश्वविद्यालये स्नातकोत्तरपरीक्षा, विद्यावारिधिपरीक्षा च मया उत्तीर्णा। तदनु सर्वमपि आत्मीयम् अध्ययनं मया इतः एव सम्पादितम्। महोदय, भवता दक्षिण कोरिया देशस्य एकस्मिन् विश्वविद्यालये अध्यापितं, तर्हि वयं ज्ञातुम् इच्छामः यत् भवतः तत्रत्य अनुभवः कः, तत्रत्य संस्कृताध्ययनस्य स्थितिः का अस्ति? मया तत्र वसता संस्कृतभाषया सह पातञ्जलं योगदर्शनमपि अध्यापितं, गौतमीयं न्यायदर्शनमपि अध्यापितं, काणादं वैशेषिकदर्शनमपि अध्यापितं। वयं जानीमः बौद्धधर्मं दर्शनं च प्रायशः सर्वे एव कोरियावासिनः समुपासते। यद्यपि वर्तमानकालिककोरियादेशे ख्रैष्टधर्मावलम्बिनां जनसङ्ख्या अपि भूयसी वर्तते, तत्र कस्मिंश्चिदपि सम्प्रदायविशेषे अविश्वसतां वर्गोऽपि महान् कश्चन वर्तते। पुनरपि सामान्यतया सामूहिकं कोरियायी चैतन्यं बौद्धधर्मदर्शनयोः चेष्टया सञ्चेष्टितं वर्तते, सञ्चेष्टितं तिष्ठते। अत एव कारणात् मन्ये कोरियावासिनां साधारण्येनापि भारतीयबोधं प्रति, संस्कृतं प्रति, संस्कृतिं प्रति, यत्किमपि भारतीयं वर्तते तत्सर्वं प्रति तत्र उत्साहः वर्तते। ते तस्मिन् तेषु तेषु विषयेषु ते श्रद्धधानाः प्राप्यन्ते, ते समुत्साहमानाः प्राप्यन्ते। कामम् अत्रत्या वयं भारतीयाः एव आत्मीयं यत्किञ्चिदपि वर्तते तत्सर्वं पुरस्कृत्य सहमाना एव भवामः। कोरियादेशे केषुचित् विश्वविद्यालयेषु संस्कृतस्य प्रारम्भिकम् अध्ययनम् अध्यापनं च भवति। तत्र तत्र विविधेषु विश्वविद्यालयेषु भारतीयदर्शनस्य विभागाः वर्तन्ते, भारतीयदर्शनम् अध्याप्यते। तत्र संस्कृतं स्वभावतः भवत्येव किञ्चित्। तत्र भारतीयराजदूतावासेऽपि संस्कृत अध्ययन अध्यापनस्य खुला दूध फ्रेश, बस फ्रेश नहीं है बेस्ट, पूछो सवाल नया, पूछो अब सेफ है क्या? हाँ ये नहीं सोचा, अरे पैकेट दूध सेफ, सबसे खुले दूध को बंद कर, अब से चल रहा है खुला, कब से खुले में नहीं सेफ की गारंटी, पैकेट है टेस्टेड फॉर क्वालिटी, ये आया अमूल डेयरी से, बंद करती हूँ इसे अभी से। अमूल ताज़ा है, 4Q क्वालिटी टेस्टेड, यानी पौष्टिक पशु आहार, क्वालिटी की जांच, अत्याधुनिक प्रोसेसिंग और बेस्ट क्वालिटी पैकेजिंग। पैकेट दूध सेफ, सबसे खुले दूध को बंद कर अब से, अमूल दूध पीता है इंडिया।
जब से माँ को नानी के यहाँ भेजा कितने चिड़चिड़े हो गए हो। बेटा टीबी है उसको। टीबी का इलाज तो यहाँ भी हो सकता है। फिर अगर वो यहाँ रहती ना तो लोग कन्नी काट रहे होते हमसे। मुझे लोग नहीं मम्मी। अरे क्या अर्जुन बहुत मिस कर रहा था तुमको और मैं भी टीवी रिमोट का सर पर समझ नहीं पा रहा था। अपनों का जोड़ है टीवी का तोड़ तो फिर भेदभाव क्यों? टीवी के इलाज में अपनों का साथ दे। काचन व्यवस्था कदाचन क्रियमाणा भवति कोरियाई वासिनः सोत्साहं तत्र भागं गृह्णन्ति। महोदय वेद दर्शन काव्य शास्त्र साहित्य भाषा विज्ञान आदि विषयेषु प्राचीन ग्रंथेषु भवान पारंगतः अस्ति। लौकिक दृष्ट्या एतेषां प्रासंगिकतां कथं निरूपयति भवान? वस्तुतः एतेषु सर्वेषु शास्त्रेषु प्रत्येकं शास्त्रं एतावत् सुविततं वर्तते यत् एकस्यापि समग्र अध्ययनाय तत्र काचित् गतिः स्यात् इत्येतदर्थमपि नैकानि जन्मानि अपेक्षन्ते। तत्र सकलेषु अपि शास्त्रेषु पारंगतेः मादृशानां का कथा कुतः प्रश्नः? वस्तुतः एतेषु शास्त्रेषु यः सन्देशः वर्तते स तथा विपुलः वर्तते तथा व्याप्तिमान् वर्तते तथा अकालकः वर्तते यत् एतेषां शास्त्राणाम् अल्पीयसो अल्पीयानपि अंशः मानवस्य जीवनं धन्यं कर्तुम् अलमस्ति। स्वल्पमप्यस्य धर्म्यस्य त्रायते महतो भयात् इति भगवान् गीतासु भाषते वयं जानीमः। अकालकानाम् एतेषां शास्त्राणां सार्वकालिकप्रासङ्गिकत्वं प्रसज्यते किमुत आधुनिकप्रासङ्गिकत्वमेव सर्वेषु अपि कालेषु एतेषां शास्त्राणां प्रासङ्गिकता सुतरां प्रसज्यते। महोदय सद्य एव भवान दिल्ली विश्वविद्यालये संस्कृत विभागस्य विभागाध्यक्ष दायित्वं स्वीकृतवान्। विभागाध्यक्ष रूपेण तत्र विभागोन्नत्यै विशिष्टतां नवीनतां वा आनेतुं भवतः सज्जताः काः सन्ति? वयं जानीमो यदा आङ्ग्लाः अत्र शासनं कुर्वाणाः बभूवुः तदा संस्कृतभाषया अपि सह तेषां सम्पर्कः सञ्जातः। संस्कृतनिबद्धग्रन्थैः सह अपि तेषां सम्पर्कः सञ्जातः। शास्त्रैः सह अपि तेषां सम्पर्कः सञ्जातः। तेषाम् अनेन सम्पर्केण सार्धं तेषाम् अनुसन्धानप्रभृतिरपि संस्कृतजगत् प्राविशत्। वयम् अनुभवामः अयं प्रवेशः संस्कृत अध्ययनस्य नवीनाः गुणवतीः काश्चन दिशः समाकारयामास। एतद्युगीनं संस्कृताध्ययनं वयं त्रिषु कल्पेषु विभज्य द्रष्टुं शक्नुमः। वयं पश्यामः यत् संस्कृत अध्ययनस्य प्रथमे कल्पे संस्कृतविद्वांसः संस्कृत अनुसन्धातारः संस्कृतग्रन्थानाम् अन्वेषणकर्मसु सम्पादनकर्मसु अनुवादकर्मसु च व्यापृताः आसन्। अयं संस्कृत अध्ययन अध्यापन शोधकर्म दिक्षु कश्चन महान् पादन्यासः आसीत्। तदनुवर्तिनि द्वितीये कल्पे तेषां ग्रन्थानां तत्र तत्र विमर्शः उपस्थापितः संस्कृतविद्वद्भिः संस्कृतम् अनुसृत्य अनुसन्धानं कुर्वद्भिः। एतस्य अनुसन्धानस्य कारणात् विविधानाम् आलेखानां प्रकाशनं जातम्। एतस्मिन् प्रकाशे विषयविषदनस्य नूतना विधयः प्रववृतिरे। अस्यां प्रवृत्तौ वयं तुलनात्मकतायाः समालोचनात्मकतायाः विश्लेषणात्मकतायाश्च गुणान् पश्यामः। संस्कृताध्ययनस्य तृतीयः कल्पः अधुना प्रवर्तमानः वर्तते। वयं संस्कृतस्य अध्यापकाः वयं संस्कृतस्य छात्राः अस्य तृतीयस्य कल्पस्य साक्षिणो वर्तामहे। वयं जानीमः प्रत्येकं शास्त्रस्य अनेके मूलग्रन्थाः तत्तत् विषयप्रतिपादकाः वर्तन्ते। तेषु ग्रन्थेषु अगणिताः टीकाग्रन्थाः वर्तन्ते।
तेषु टीका ग्रंथेषु न केवलं मूल ग्रंथानां आशय विशेषा एव विशदीकृताः वर्तन्ते, परं विविधैः संवादैः विविधैः विसंवादैः ते ग्रंथाः तेषां तेषां मूल ग्रंथानां आशयाः विशदीकृताः समर्थिताः वर्तन्ते। साम्प्रतं आधुनिकैः संस्कृत छात्रैः तत्र तत्र विषयेषु शोधकर्म निरतैः तेते विषयाः तेते आशयाः विशदनीयाः, अयं तेषां कृते नूतनः अवसरः वर्तते। अन्ते संस्कृत छात्रेभ्यः शोधार्थिभ्यश्च भवान् किं सन्देशं प्रदातुम् इच्छति? विश्वविद्यालयेषु संस्कृत छात्रेषु मूलग्रन्थानां तत्रत्य टीकाग्रन्थानां वा अध्ययनस्य प्रवृत्तेः अभावः परिलक्ष्यते। प्राध्यापकाः अपि तान् एतदर्थं न प्रवर्तयन्ति न प्रेरयन्ति। अहं तु दृढं विश्वसिमि यत् छात्राः तेषां ग्रन्थानाम् अध्ययनकर्मणि प्रवृत्ताः भवेयुः, प्रवृत्तिमन्तो भवेयुः। अध्यापकाः तत्र तत्र प्रेरयितारो भवेयुः। अयं विश्वविद्यालयसंस्कृतविभागस्य विभागानां गुरुकुलीकरणस्य समयः, अयं तेषां विद्यापीठीकरणस्य समयः। आधुनिकशोधविधिप्रविधिस्तु अनुसरणीयः एव, अनुपालनीयः एव, अनुवर्धनीयः एव। यूनः संस्कृतछात्रान् सम्बोधयितुं कामः अहं वदामि, संस्कृतम् अस्माकम् अस्मिता अस्ति, भविष्यच्च अस्मितावतामेव भवति। अहं जानामि भवन्तः अस्मितावन्तः, भवन्तः भविष्यद्वन्तः। महोदय, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं भूरिशः धन्यवादः, नमो नमः। साधुवादाः, मङ्गलं भवतु भवताम्। शोभनम्। प्रियदर्शकाः, संवादैः सह एव वार्तावल्याः गीतानुवादस्पर्धा तु सुतरां लोकप्रियताम् आवहति। अपि स्मर्यते भवद्भिः अस्माकीनं स्पर्धागीतम्? सजन रे झूठ मत बोलो, खुदा के पास जाना है, न हाथी है न घोड़ा है, वहाँ पैदल ही जाना है। सजन रे झूठ मत बोलो, खुदा के पास जाना है, न हाथी है न घोड़ा है, वहाँ पैदल ही जाना है। सजन रे झूठ मत बोलो। सुहृद् दर्शकाः, एतस्य गीतस्य गीयतानुकूलाः मौलिकानुवादाः एतस्य मासस्य 23 दिनाङ्कं यावत् अत्र वार्तावल्यै प्रेषणीयाः। ततः अग्रिमायां वार्तावली प्रस्तुत्यां स्पर्धा विजेत्री निर्णयः करिष्यते। सम्प्रति भवद्भिः दर्शकैः साकं संवाद साधकः एषः अङ्कः तु अर्धहोरावसानवेलाम् आसन्नः अस्ति। अनिच्छद्भिः अपि अस्माभिः सर्वैः कालमर्यादा नहि अतिक्राम्या। एतदर्थं तु रविचन्द्राभ्याम् एव महान् आदर्शः उपस्थाप्यते। अतः तौ एव रविचन्द्रौ भवदीय जीवनेषु तेजः मार्दवं च आविष्कुर्वताम्। इति शुभम् अभिलषमाणाः वयं पुनः मिलामः नवाङ्क प्रस्तुत्या समम् इति उद्घोषयन्तः पुरस्कुर्मः अस्मदीयं पुनः नमः। सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभूसमर्चना विधीयताम्।